पार्श्वनाथ भगवान की जय। ओम नमः सिद्धेभ्य, ओम नमः सिद्धेभ्य, ओम नमः सिद्धेभ्य। श्री वीतरागाय नमः। ओम नमो हते भगवते श्रीमते पार्थिथंकराय द्वादश प्रवेशाय सर्वध्यानाय पवित्राय सर्वज्ञाय स्वयंभुवे सिद्धाय बुद्धाय परमात्मे परम सुखाय त्रिलोके मयि व्याप्ताय अनंत संसार चक्र परिवर्तनाय अनंत दर्शनाय अनंत ज्ञानाय अनंत सुखाय अनंत वीराय त्रिलोके वशंकराय सत्य ज्ञानाय सत्य प्राणाय धरणि मंडल मंडल मंडिताय सिहारिका श्रावक श्राविका विमुख चतुसंग उपसर्ग विनाशनाय घाती करम विनाशनाय घाती करम विनाशनाय अपवायम छिन्न विविधि मृत्युम अतिकामं प्रतिकामं क्रोधं सर्वोत्सर्गं सर्वविघ्नं सर्वभयं सर्वराज्यभयं सर्वाग्निभयं सर्वशत्रुभयं सर्वचोरभयं सर्वदुष्टभयं सर्वमृगभयं सर्वचक्रं भयं सर्वपरमन्त्रं सर्वसूर्यरोगं सर्वक्षयरोगं सर्वकुष्ठरोगं सर्वक्रूररोगं सर्वनरमारे सर्वगजमारे सर्वासमारे सर्वगौमारे सर्वमहिषमारे सर्वधन्यमारे सर्ववृक्षमारे सर्वगुलमारे सर्वपत्रमारे सर्वपुष्पमारे सर्वफलमारे सर्वराष्ट्रमारे सर्वदेशमारे सर्वविस्मारे सर्वेतासाक्रिभयं सर्वेदनीयं सर्वमोहनीयं सर्वकर्माष्टकं छिन्न। ओम सुदर्शन महाराज मम चक्रम विक्रम तेजो शौर्य वीर्य शांति कुरु कुरु सर्व जनानंदनम सर्वभव्यानंदनम सर्व गोकुलानंदनम सर्व ग्राम नगर खेत करवट मटन प्रतन द्रोणा मुख संभानंदनम सर्वलोकानंदनम सर्वदेशानंदनम सर्वयजानंदनम सर्व दुख हन हन दय दय पच पच कुट कुट शीघ्रं शीघ्रं यत् सुखं ते लोकेषु व्याधिवसन वर्जितम् अभ्यंतमे क्षेम आरोग्यं स्वस्तिरत्सु विधीयते। शिवमस्तु कुलगोत्र धन धान्य सदास्तु। चंद्रप्रभु वासुपूज्य मल्ली वर्मा प्रधान सीतनाथ मुनीश्वर नैनाथ पार्श्वनाथ देव्यो नमः। श्री शांतिरस्तु शिवमस्तु जयोस्तु नित्यमारोग्यमस्तु सर्वेषां पुष्टिरस्तु तुष्टिरस्तु समृद्धिरस्तु कल्याणमस्तु सुखमस्तु अभिवृद्धिरस्तु कुलगोत्र धन धान्य सदास्तु। श्री सर्वबलायु आरोग्य ऐश्वर्य अभिवृद्धिरस्तु। ओम ह्रीं नमो संपूर्ण कल्याण मंगल रूप मोक्ष पुरुषार्थ भवतु। ओम नमो भगवते भगवते श्रीमते प्रक्षणा से दोष कलमसाय दिव्य तेज मूर्ति नमः। श्री शांति नाथाय शांति कराय सर्व पाप नाशनाय सर्व विघ्न विनाशनाय सर्व रोगोपशम विनाशनाय सर्व प्रकरण क्षुद्रोपद्रव विनाशनाय सर्व क्षाम डामर विनाशनाय। ओम राम ह्रीं ह्रौं हर्षियोषाय नमः। सर्व देशस्य चतुर्विशस्य तथैव सर्वविश्वस्य तथैव मम शांति धारा कर्तनाम श्रेष्ठी श्रीमान रविकांत जैन जी से परिवार से श्रेष्ठी श्रीमान गौरव जैन जी रजनी जैन जी मेरू जैन जी से परिवार से वीरेंद्र जी से परिवार से मंजू जी से परिवार से सब ज्ञानदान गुरुकुल के छात्र छात्रा से परिवार से सब संस्थान अभ्यदान के कार्यकर्ता से परिवार से सब देखने वाले सुनने वाले से परिवार से सब शांति कुरु कुरु तुष्टिम कुरु कुरु पुष्टिम कुरु कुरु स्वाहा। शांति शिरोदर्जने सरसा सेनानां शांति निरंतर तपो भविभावितानां शांति कसाय जयव्रतिवैभवानां शांति सेवामहिमानि पुंगितानां संपूजिकानां प्रतिपालिकानां सामानि तपोधनानां एतस्य राष्ट्रस्य पुरस्य आज्ञा करोतु शांति भगवान जिनेन्द्रं करोतु शांति भगवान जिनेन्द्रं करोतु शांति भगवान जिनेन्द्रं करोतु शांति भगवान जिनेन्द्रं करोतु शांति चौबीसों जिनेन्द्रं। 1008 श्री शांतिनाथ भगवान की जय। श्री मुनीश्वरनाथ भगवान की जय। चिंतामणि पार्श्वनाथ भगवान की जय।